ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚುಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಓಂ ನಮ ಶಿವಾಯ ಎಲ್ಲರಿಗೂ ಮಹಾಶಿವರಾತ್ರಿಯ ಶುಭಾಶಯಗಳು ಸ್ನೇಹಿತರೆ ಇವತ್ತು ನಾನು ಮಹಾಮೃತ್ಯುಂಜಯ ಸ್ತೋತ್ರವನ್ನು ಹೇಳ್ಕೊಡಕ್ಕಂತ ಸ್ನೇಹಿತರೆ ಆರೋಗ್ಯ ಆಯುಷ್ಯ ನೆಮ್ಮದಿಯನ್ನು ಕೊಡುವಂತಹ ಈ ಒಂದು ಸ್ತೋತ್ರವನ್ನು ತಪ್ಪದೇ ಎಲ್ಲರೂ ಹೇಳ್ಕೊಂಡು ಆ ಶಿವನ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರ ಆಗ್ರಿ ಸ್ನೇಹಿತರೆ ಬರೀ ಸ್ತೋತ್ರ ಯಾವ ಥರ ಇದೆ ಅಂತ ನೋಡೋಣ ಮಹಾಮೃತ್ಯುಂಜಯ ಸ್ತೋತ್ರ ರುದ್ರಂ ಪಶುಪತಿ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ ओम् अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्खण्डेयऋषिः अनुष्टुप्छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्तर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः रुद्रं पशुपतिं स्थाणुं नीलकण्ठं मुमापतिम् नमामि शिरसा देवं किं नो करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो करिष्यति गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो करिष्यति द्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणीं नमामि शिरसा देवं किं नो मृत्यु करिष्यति भस्मद्गूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्यु करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो करिष्यति अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्यूकरिष्यति प्रलयस्थितिकर्तारमादिकर्तारमीश्वरम् नमामि शिरसा देवं किं नो मृत्यु करिष्यति प्युमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्यु करिष्यति गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्यु करिष्यति अनाथपरमानन्दम् कैवल्यपदगामिनं नमामि शिरसा देवं किं नो करिष्यति स्वर्गापवर्गादातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्यु करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्यु करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्तु करिष्यते उत्पत्तिस्थितिसंहारकर्ता रामेश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्तु करिष्यते मार्कण्डेयकृतं स्तोत्रं यः पटेच्छिव सन्निधौ तस्य मृत्तु भयं नास्ति नाग्नीचरौ भयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वां स्तोत्रं सर्वसिद्धिप्रदायकम् मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोघैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वचित्तोऽहं सदा वृड इति विज्ञाप्य देवेशम् त्रयंबकाक्यामनं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगीनां पतये नमः इति मार्कण्डेयपुराणे मार्कण्डेयकृतमहामृत्युञ्जयस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु हर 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 महादेव नुडुदिल्ल स्नेहित्रे स्तोत्रे अवतरे दत्त ಆದರೆ ನೀವು ಎಲ್ಲರೂ ಹೇಳಿ ಆ ಶಿವನ ಕೃಪೆಗೆ ಪಾತ್ರ ಆಗಲಿ ಥ್ಯಾಂಕ್ಸ್ ಫಾರ್ ವಾಚಿಂಗ್ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮತ್ತೆ ಇನ್ನೊಂದು ವಿಡಿಯೋದೊಳಗೆ ಸಿಗ್ತೀನಂತ